श्रीजयदेवमहाकविवरिचिता गीतगोविन्दायां द्वादशाष्टपदिः पश्यति दिशि दिशि रहसि भवन्तं त्वददर मधुरमधूनि पिबन्तं नादहरे जगन्नादहरे सीदति राधावासगृहे त्वदपि सरणरभसेन वलन्ति पतति पदानि कियन्ति चलन्ति नादहरे जगन्नादहरे सीदति राधा वासगृहे विहितविशद बिसखि सलयवलया जीवति परमिहत वरति कलया नादहरे जगन्नादहरे सीदति राधा राधावासगृहे मुहुरवलोकितमण्डनलीला मदिरिपुरहमिति भावनशीला नादहरे जगन्नादहरे सीदति वासगृहे त्वरितमुपैति न कथमभिसारं हरिरिति वदति सखिमनुवारं नादहरे जगन्नादहरे सीदति वासगृहे श्लिष्यति चुम्बति जलधरकल्पं हरिरुपगत इति तिमिरमनल्पं नादहरे जगन्नादहरे सीदति वासगृहे भवति विलम्बिणि विगलितलज्जा विलपतिरोदिति वासकसज्जा नादहरे जगन्नादहरे सीदति राधा वासगृहे श्री राधावासगृहे श्रीजयदेवकवेरिदमुदितं रसिकजनं तनुतामतिमुदितं नादहरे जगन्नादहरे सीदति राधा वासगृहे विपुलपुलकपाळि स्वीतसीत्कारमन्तर्जनितजडिमकाकुव्याकुलं व्याहरन्ती तव किव विदत्ते मन्दकन्दर्पचिन्तां रसजलदिनिमग्ना ध्यानलग्ना मृगाक्षी आङ्गेष्वाभरणं करोति बहुशः पत्रेऽपि सञ्चारिणि प्राप्तं त्वां परिशं कते वितनुते शय्याञ्चिरन्ध्यायति इत्याकल्पविकल्पतल्परचनासङ्कल्पलीलाशतव्यासक्तापि विना त्वयावथरणुर्नैशा निशां नेष्यति किं विश्राम्यसि कृष्णभोगिभवने भाण्डीरभूमिमीरुहि भ्रातर्याहि न दृष्टिगोचरमितः सानन्दानन्दास्पदम् राधाया वचनं तदध्वगमुखान्नन्दान्तिके गोपतो गोविन्दस्य जयन्ति सायमतिथिप्राशस्त्यगर्भागिरः अत्रान्तरे च कुलटाकुलवर्त्रपातसञ्जातपातक इव स्फुटलाञ्चनश्रीः वृन्दावनान्तरमदीपयदः शुजालैः दिक्सुन्दरी प्रसरति शशिधरबिम्बे विहत विलम्बे च माधवे विदुरा विरचितविविधविलापं सा परितापं चकारोच्चैः